वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। सर्वेभ्यः नमः। शुद्धिकौमुदी वर्गे एतदस्ति 32तमं सत्रम्। सर्वादौ सत्रम् इति शब्दस्य विषये एव केषाञ्चित् प्रश्नः आसीत्, अतः स्पष्टीकरोमि। सत्रशब्दस्य वस्तुतः अर्थः अस्ति यज्ञः इति। अस्माकम् अध्ययनम् अध्यापनम् इत्यादिकमपि यज्ञसदृशमेव। यथा गीताज्ञानयज्ञः इति शब्दस्य प्रयोगः क्रियमाणः आसीत् अस्ति च, तद्वदेव एषोऽपि कश्चन यज्ञः, ज्ञानयज्ञः। तस्मात् कारणात् प्रथमं सत्रं द्वितीयं सत्रम् इति कालांशः इत्यर्थे। केषुचित् राज्येषु अवधिः इति शब्दस्य प्रयोगः क्रियते। पीरियड् इत्यर्थे, फस्ट् पीरियड् सेकेण्ड् पीरियड् इत्यर्थे अवधिः इत्युच्यते, कुत्रचित् कालांशः इत्युच्यते। तस्मिन् अर्थे सत्रशब्दस्य प्रयोगः क्रियते। परम्परया एषः अर्थः सिद्ध्यति, अतः एतस्य शब्दस्य प्रयोगः क्रियते अस्माभिः। भवतु अस्मिन् 32तमे सत्रे वयं शुद्धिकौमुदी पुस्तके 1600तमं पृष्ठं परिशीलयामः। तत्र अन्तिमं वाक्यम् अस्ति, भवान् माम् एतं विषयं श्वः स्मारयतु कृपया। कश्चन जनः कञ्चित् कमपि विषयम् उक्तवान्। तस्मिन् विषये एषः अग्रे किं करणीयम् इति न उक्तवान्। इदानीं न वदिष्यामि, श्वः परिहारं वदिष्यामि। तदर्थं भवान् माम् एतं विषयं श्वः कृपया स्मारयतु, तदा किं करणीयमिति वदिष्यामि इति सः वदन् अस्ति। अत्र भवान् एतं विषयं मां स्मारयतु इति प्रयोगः कृतः अस्ति। विषयं मां स्मारयतु इति प्रयोगः कृतः अस्ति। एषः प्रयोगः न दोषाय। तर्हि दोषः स्यात् इति कथं संशयः उत्पन्नः इति चेत्, गतिबुद्धिप्रत्यवसानार्थ शब्दकर्म अकर्मकाणाम् अणिकर्ता सः णौ, एतेषाम् अण्यन्तावस्थायां यः कर्ता भवति सः ण्यन्तावस्थायां कर्म भवति इति सर्वम् उक्तमस्ति खलु। तत्र गतिबुद्ध्यादिसूत्रे स्मृधातुः नान्तर्भवति। स्मारयति इति वदति, तत्र स्मृधातुः प्रयुक्तः अस्ति, सः अन्तर्गतः न भवति। गतिबुद्धि इति सूत्रेण बुद्ध्यर्थकानां प्रयोगे अण्यन्तकर्तुः कर्मसंज्ञा विहिता। ततः द्वितीया। सिद्धान्तकौमुद्याः पङ्क्तिः अस्ति, सूत्रे ज्ञानसामान्यर्थानामेव ग्रहणम् न तु तद्विशेषार्थानाम् इत्यनेन दृशेश्च वार्तिकस्य कथनात् ज्ञाप्यते। तेन स्मारयति जिघ्रति इत्यादीनां न, इत्युक्ते एतेषां ण्यन्तावस्थायां कर्मत्वं न इत्यभवत्। स्मारयति घ्रापयति वा देवदत्तेन, अतः
देवदत्तेन स्मारयति, देवदत्तेन घ्रापयति। एतेन क्रमेण एतद्वाक्यं भवान् मया एतं विषयं स्मारयतु इति वक्तव्यमासीत्। माम् एतं विषयं स्मारयतु इति कथं संगच्छते इति प्रश्नः भवति। उत्तरं तु एतस्य पठनात् स्मारयतेः प्रयोगे अण्यन्तकर्तुः तृतीया एव इति भासते। एतद्विषये तत्त्वबोधिनीकारः लिखति आध्यानार्थकस्य एव स्मरतेः न तु चिन्तार्थकस्य। स्मारयत्येनं वनगुल्म इत्यत्र तु नेरणौ इति सूत्रे भाष्ये प्रयोगादेव कर्मत्वं बोध्यम् इति उक्तम् अस्ति। किंचित चिन्तनीयः विषयः अस्ति, सावधानम् अवगच्छामः। इदं तु तात्पर्यम्। स्मृ इति धातुद्वयम् अस्ति। एकः आध्यानार्थकः, स्मृ आध्याने इति एकः धातुः अस्ति। आध्यानं नाम उत्कण्ठापूर्वकं स्मरणं। सामान्यं स्मरणं न, अत्यन्तम् उत्कण्ठा तत्र भवति। उत्कण्ठापूर्वकं स्मरणमेव आध्यानम्। पुनः अपरः धातुः अस्ति स्मृ चिन्तायाम्। अपरः चिन्तार्थकः। स्मृ आध्याने इति एक धातुः। आध्यानं नाम उत्कण्ठापूर्वकं स्मरणं, तस्मिन् अर्थे एकः धातुः अस्ति। पुनः स्मृ चिन्तायाम् इति अन्यः धातुः। अस्य अर्थस्तु चिन्ता इत्येव। तत्र आध्यानार्थकस्य स्मृ धातोः प्रयोगे अण्यन्तकर्तुः तृतीया, चिन्तार्थकस्य स्मृ धातोः प्रयोगे अण्यन्तकर्तुः द्वितीया कर्मसंज्ञायाः सद्भावात्। अतः वयं सामान्याः पाठकाः मनसि एवम् आकलनं कुर्मः। स्मृ धातुः द्विधा अस्ति, धातुद्वयमस्ति। स्मृ आध्याने इति एकः धातुः, तस्य अर्थस्तु उत्कण्ठापूर्वकं स्मरणम् इत्यर्थे तस्य प्रयोगः क्रियते। अन्यः धातुः अस्ति स्मृ चिन्तायां। सामान्यतः वयं चिन्तयति, चिन्तां करोति इत्यादि वदामः। सर्वत्रापि स्मृ चिन्तायाम् इति धातुः। तत्र आध्यानार्थकत्वम् अस्ति चेत् तृतीया विभक्तिः, चिन्तार्थकत्वम् अस्ति चेत् कर्मत्वम्, अतः तस्य द्वितीया विभक्तिः इति अवगच्छामः चेत् स्पष्टं भवति। चिन्तार्थकस्य स्मृ धातोः प्रयोगे अण्यन्तकर्तुः द्वितीया कर्मसंज्ञायाः सद्भावात्। अणिकर्ता सह नौ इत्यस्ति किल, इत्युक्ते तस्य नौ निजन्ते कर्मत्वमस्ति इति। तद्वदेव अनन्तरं वार्तिकादिषु उक्तमस्ति स्मृ धातोः विषये आध्यानार्थकः स्मृ धातुः अस्ति चेत् तस्य कर्मत्वम्। देवदत्तः प्रियां स्मरति। देवदत्तः प्रियां स्मरति। एतद् वाक्यमस्ति अणिजन्तं वाक्यं, निजन्तं नास्ति अत्र। देवदत्तः प्रियां स्मरति। अत्र आध्यानार्थकता अस्ति।
आध्यानं नाम किम्? उत्कण्ठापूर्वकं स्मरणम्। अतः प्रिया खलु सा, अतः उत्कण्ठापूर्वकं स्मरणम्। प्रियां स्मरति सः, अतः तस्मिन् देवदत्ते उत्कण्ठा अस्त्येव, उत्कण्ठापूर्वकमेव सः स्मरति, अतः आध्यानम् अत्र अस्ति। अतः यज्ञदत्तः देवदत्तेन प्रियां स्मारयति। यज्ञदत्तः इति देवदत्तस्य सुहृत् अस्ति। सः सुहृत्, एषः सुहृत् देवदत्तः प्रियाम् उत्कण्ठापूर्वकं यथा स्मरेत् तथा सः करोति। तदा किं भवति? यज्ञदत्तेन यज्ञदत्तः देवदत्तेन प्रियां स्मारयति इति अण्यन्तकर्तुः देवदत्तात् तृतीया विभक्तिः भवति। स्मरति सः प्रियां, किन्तु उत्कण्ठापूर्वकं स्मरति, तस्मात् कारणात् द्वितीया विभक्तिः न भवति, तृतीया विभक्तिः। इदानीम् अन्यत् वाक्यं स्वीकुर्मः। रामः विषयं स्मरति। अत्र न आध्यानम्। रामः किमपि एकं सुभाषितं स्मरति अथवा विषयं स्मरति, एतद् स्मरणं यदस्ति आध्यानं न, उत्कण्ठापूर्वकं स्मरणं न, सामान्यतः स्मरणमस्ति एतद्। रामः विषयं स्मरति, अत्र न आध्यानं, स्मरणमात्रम् अस्ति अत्र। अतः पिता रामं विषयं स्मरति, स्मारयति। पिता रामं विषयं स्मारयति इति अण्यन्तकर्तुः कर्मता, ततः द्वितीया च। अतः वयं सामान्य व्यवहारे गोविन्दः सुरेशं विषयं स्मारितवान्, माता पुत्रीं विषयं स्मारयति इत्यादिकं यद्वदामः तद् शुद्धमेव। श्वः भवान् एतं विषयं मां स्मारयतु, एवं प्रयोगं कुर्मः, तत्र दोषः नास्ति इति तात्पर्यम्। अग्रिमं वाक्यम्। तेन ग्रामे कानिचन दिनानि उषितानि। बहूनां मुखात् एतादृशवाक्यानि निस्सरन्ति। केनचित् कारणेन देवदत्तः ग्रामं गच्छति, तत्र सः कानिचित् दिनानि तिष्ठति, कानिचित् दिनानि सः तत्र वसति। देवदत्तेन ग्रामे कानिचन दिनानि उषितानि, एवं प्रयोगः श्रूयते। उषितानि इति बहुवचनप्रयोगः असाधुः। उषितम् इति एकवचनप्रयोगः स्यात्। देवदत्तेन कानिचन दिनानि ग्रामे उषितम् इति एकवचनमेव वक्तव्यम्। किमर्थम् इति चेत् वसति इत्यस्ति, वसनिवासे इति धातुः। वस धातुः अकर्मकः। अत्र तस्य क्तप्रत्ययः भावे। सकर्मकः धातुः अस्ति चेत् कर्मणि क्तप्रत्ययः भवति। अकर्मकः धातुः अस्ति चेत् भावे क्तप्रत्ययः भवति। भावार्थे क्तप्रत्यये कृते औत्सर्गिकम् एकवचनं नपुंसकता च प्राप्यते। तदर्थम् उषितम् इत्येव एकवचनम्, औत्सर्गिकम् एकवचनं, पुनः सामान्ये नपुंसकम् इति नपुंसकत्वम्। अतः तेन ग्रामे उषितम् इति सिद्धं भवति।
बहुवचनस्य कथमपि न प्रसक्तिः अत्र। अतः तेन उषितम् इति प्रयोगः एव शुद्धः। वयं जानीमः भावे प्रयोगे कर्तारः यावन्तः वा भवन्तु क्रियापदं तु एकवचनान्तमेव भवति। बालेन हस्यते, बालाभ्यां हस्यते, बालैः हस्यते, तदेव क्तप्रत्ययान्तं रूपम् अस्ति चेत् बालेन हसितं, बालाभ्यां हसितं, बालैः हसितं, हसितं, रुदितं, उत्थितं, उपविष्टम् इत्यादीनि सर्वत्रापि समाना गतिः भवति। तर्हि प्रश्नः भवति, कानिचन दिनानि इत्यस्ति खलु, तेन ग्रामे कानिचन दिनानि इत्यस्ति खलु। कानिचन दिनानि इत्यस्य बहुवचनान्ततां दृष्ट्वा प्रयोक्त्रा उषितानि इति बहुवचनान्तप्रयोगः कृतः स्यात्। किन्तु कालवाचिनः द्वितीयान्तपदस्य क्रियापदस्य च न कोऽपि वचनसम्बन्धः। कानिचित् दिनानि इति बहुवचनम् अत्र प्रयुक्तमस्ति, तस्मात् कारणात् उषितानि इति वक्तव्यम् इति भ्रमः न करणीयः। तस्य अस्य च सम्बन्धः नास्ति। किन्तु कालवाचिनः द्वितीयान्तपदस्य क्रियापदस्य च न कोऽपि वचनसम्बन्धः। कर्मणि प्रयोगे तु फलाश्रयस्य कर्मणः क्रियापदगतायाः संख्यायाः च सम्बन्धः भवति। कुत्र? कर्मणि प्रयोगे। रामेण फलं खादितं, फले खादिते, फलानि खादितानि, कर्मणि प्रयोगः अस्ति, अतः तत्र वचनस्य सम्बन्धः अस्ति। अतः अत्यंत संयोग द्योतकं कालवाचि द्वितीयान्तपदं बहुवचनान्तं चेदपि क्रियापदम् एकवचनान्तमेव भवति भावे प्रयोगे। अतः एतं संशयं परिहर्तुम् एकः उपायः आश्रयितुं शक्यते। कः इति चेत्, तेन ग्रामे कानिचन दिनानि यावत् उषितम्। मध्ये वयं यावत् इत्यस्य प्रयोगं कुर्मः, तेन अस्माकं बहुवचनं वक्तव्यं वा इति संशयः न भवति। अतः वयं तु सरलतया सः नगरं गच्छति, तत्र 10 दिवसान् यावत् तिष्ठति। भावे प्रयोगे तत्र 10 निमेषान् यावत्, 10 दिवसान् यावत् स्थीयते। तेन मध्ये यावत् इत्यस्य निवेशनेन बहुवचनं प्रयोक्तव्यम् इति भ्रमः सामान्यतः निवारितः भवति। तस्मात् कारणात् अस्माकं वर्गः 10 दिवसान् यावत् प्रवर्तते। 10 दिवसान् यावत् प्रवर्तते मध्ये यावत् इति योजयामः। एषः वर्गः 10 दिवसान् यावत् प्रवृत्तः, 10 दिवसान् यावत् वर्गः प्रवृत्तः। एवं यावत् इत्यस्य योजनेन संशयः न्यूनः भवति। तथा अनुसरणं कर्तुं शक्यते। अग्रिमं वाक्यमस्ति, यदि सन्देहः तर्हि मां प्रष्टव्यम् आसीत्। कश्चन ज्येष्ठः तस्य सहायकं जनं वदति, भवान् गत्वा एतत् कार्यं कृत्वा आगच्छतु इति। सः कृतवान्, किञ्चित् अन्यथा कृतवान्।
आगमनानन्तरम् एषः पृच्छति किमर्थम् एवं कृतवान् इति। किं करणीयम् इति अहं न ज्ञातवान्, तदर्थम् एवं कृतवान् इति सः उत्तरं वदति। तदा एषः वदति यदि सन्देहः तर्हि मां प्रष्टव्यमासीत्, भवतः हस्ते दूरवाणी आसीत् एव। यदि सन्देहः अस्ति मां प्रष्टव्यम् आसीत् इति वाक्यप्रयोगः। एवमेव केषुचित् प्रसङ्गेषु वयं वदामः किमपि प्रवृत्तं मां न सूचितवन्तः एव, तदा अहं वदामि खेदेन मां सूचनीयम् आसीत्, यथा मां प्रष्टव्यम् आसीत् तद्वदेव मां सूचनीयम् आसीत् इति वदेम कदाचित्। मां प्रष्टव्यम् आसीत् अथवा मां सूचनीयम् आसीत् इति मां प्रष्टव्यम् आसीत् इति वाक्यरचना दोषयुक्ता। तर्हि किं वक्तव्यम्? अहं प्रष्टव्यः आसम्, मां प्रष्टव्यम् आसीत् न अहं प्रष्टव्यः आसम् इति प्रयोगः उचितः। किमर्थम् इति चेत् ज्ञीप्सार्थकः प्रच्छधातुः, प्रच्छज्ञीप्सायाम् इति धातुः। ज्ञीप्सार्थकः प्रच्छधातुः सकर्मकः, तस्मात् तव्यत् प्रत्ययः कर्मार्थे प्रष्टव्यम् इत्यत्र। कर्मार्थे तव्यत् प्रत्ययः, सः कर्म अभिधत्ते। एवं तव्यता अभिधानात् कर्मणः प्रथमा विभक्तिः स्यात्। अस्मच्छब्दस्य प्रथमैकवचनान्तं रूपम् अहम् इति, तस्य पुंस्त्वात् प्रष्टव्यशब्दस्यापि पुंस्त्वम्। अहं प्रष्टव्यः आसम्, अहं विश्वासः एतद् वाक्यं वदन् अस्ति चेत् सः वदति अहं प्रष्टव्यः आसम्। यदि एतद् वाक्यं विश्वासः न वदति, अन्या काचित् भगिनी वदति, स्त्री वदति चेत् अहं प्रष्टव्या आसम्, अहं प्रष्टव्या आसम् इति वक्तव्यं स्यात्। अस्मच्छब्दप्रयोगे उत्तमपुरुषता स्यात्। अहं प्रष्टव्यः आसम् उत्तमपुरुषत्वम्। अतः अहं प्रष्टव्यः आसम् इति वाक्यं प्रयोक्तव्यम्। पूर्वं मया द्वितीयं वाक्यम् उक्तं, मां सूचनीयम् आसीत्, तत्रापि शुद्धं रूपं भवति अहं सूचनीयः आसम्। यदि स्त्री वदति अहं सूचनीया आसम्, यदि बहुवचनस्य प्रयोगः क्रियते वयं प्रष्टव्याः आस्म, वयं सूचनीयाः आस्म इति वक्तव्यम्। प्रादेशिकभाषायाः प्रभावस्य कारणतः केचन साधुत्व असाधुत्वादिकम् अविचिन्त्य मां प्रष्टव्यम् आसीत् इति वदन्ति। पदपदार्थसम्बन्धादिकं प्रायः न चिन्तयन्ति ते। एषः दोषः प्रायः सर्वेषु अपि राज्येषु समानः अस्ति। अतः कार्यकर्तृभिः भाषाभ्यासिभिः अस्माभिः एतद्विषये किञ्चित् जागरूकता ओढव्या। यदि संशयः भवति तर्हि अहं प्रष्टव्यः। अग्रे गच्छामः। अग्रिमं वाक्यमस्ति, कश्चन भक्तः अस्ति, सः भगवन्तम् इन्द्रम् उद्दिश्य तपः करोति। इन्द्रः प्रत्यक्षः अभवत्। किम् अकरोत् इन्द्रः अनन्तरम् इति चेत् इन्द्रः वरम् अनुगृह्णाति। भक्तः तपः कृतवान् अस्ति, अतः इन्द्रः
वरम अनुगृह्णाति। वरम अनुगृह्णाति इति प्रयोगः दोषाय। वरम अनुगृह्णाति तर्हि किं वक्तव्यं? वरेण अनुगृह्णाति। इन्द्रः वरेण अनुगृह्णाति इति वक्तव्यम्। प्रार्थनां कः करोति? भक्तः। भक्तः प्रार्थयते, इन्द्रः भक्तम् अनुगृह्णाति। अनुग्रह क्रियायाः कर्मः भक्तः न तो वरः। यः प्रार्थनां कृतवान् अस्ति तं भक्तम् इन्द्रः अनुगृह्णाति। वरः प्रार्थनां न अकरोत्, वरः तपः न अकरोत्, अतः इन्द्रः वरस्य अनुग्रहं न करोति, भक्तस्य अनुग्रहं करोति। अनुग्रह क्रियायाः कर्म भक्तः न तु वरः। ग्रह धातोः द्विकर्मकत्वं तु नास्ति। द्विकर्मकाः धातवः ये सन्ति, दुह्याच पचि दण्ड रुधि प्रच्छि इत्यादि इत्यादि वयं जानीमः। द्विकर्मक धातूनाम् एकः संग्रह अस्ति। तत्र द्विकर्मक धातुषु ग्रह धातुः न प्रविष्टः अस्ति। ग्रह धातोः द्विकर्मकत्वं तु नास्ति, अतः वरस्य न कर्मत्वम् अपितु करणत्वम्। करणे तृतीया, अतः वरेण अनुगृह्णाति इति प्रयोक्तव्यम्। देवः भक्तं वरेण अनुगृह्णाति। तदेव आशिष शब्दस्य प्रयोगं कुर्मः चेदपि देवः भक्तं आशिषा अनुगृह्णाति। भक्तं आशिषम् अनुगृह्णाति न, भक्तं आशिषा अनुगृह्णाति एवं वक्तव्यम्। अग्रिमं वाक्यमस्ति। एतानि वाक्यानि संस्कृतभाषायाम् अनुवदत। बहूनां राज्यानां पाठ्यपुस्तकेषु अपि एतद् वाक्यं भवति, परीक्षायामपि एवं सूचना भवति। एतानि वाक्यानि संस्कृतभाषायाम् अनुवदत। संस्कृतभाषया अनुवदत इति प्रयोक्तव्यम्। संस्कृतभाषायां न, संस्कृतभाषया अनुवदत इति प्रयोक्तव्यम्। किमर्थम् इति चेत् अनुवादकार्ये भाषायाः करणत्वं न तु अधिकरणत्वम्। अधिकरणमस्ति चेत् सप्तमी विभक्तिः, करणमस्ति चेत् तृतीया विभक्तिः। अतः संस्कृतभाषया अनुवदत इति वाक्यरचना एव साध्वी। अन्यदपि वाक्यं वदामः एव। बहवः संस्कृते सम्भाषणं करोतु इति वदन्ति, न, संस्कृतेन सम्भाषणं करोति। भवान् संस्कृतेन सम्भाषणं करोतु। संस्कृतेन सम्भाषणं कुरु। तस्मिन् गीते संस्कृते सम्भाषणं कुरु इति नास्ति, संस्कृतेन सम्भाषणं कुरु। मातृभाषायां कदाचित् सप्तमी विभक्तिः स्यात्, किन्तु संस्कृतेन तु भाष्यते चेत् भाषायाः करणत्वं। करणत्वम् अस्ति चेत् करणे तृतीया। संस्कृतेन भाषणं करोमि, त्वं संस्कृतेन भाषणं कुरु, एवं वाक्यप्रयोगः करणीयः संस्कृतेन इति। अग्रे कश्चन बालः मिलति, तेन सह सम्भाषणं प्रवर्तमानमस्ति। भवान् विद्यालयं कथं गच्छति इति एषः प्रश्नं पृच्छति। तदा बालः वदति, लोकयाने विद्यालयं गच्छामि।
त्रिचक्रिकायां वा गच्छामि। अस्माकं विद्यालयस्य पक्षतः एव लोकयानस्य व्यवस्था अस्ति, अतः अहं लोकयाने विद्यालयं गच्छामि। कदाचित् लोकयानं न आगतं चेत् त्रिचक्रिकायां गच्छामि। अतः वाक्यमस्ति लोकयाने विद्यालयं गच्छामि, त्रिचक्रिकायां वा गच्छामि इति। किन्तु ग्रन्थकारः लिखति लोकयानेन त्रिचक्रिकया इति तृतीयान्तं पदं प्रयोक्तव्यम्। गमनक्रियायां यानं साधनं भवति, अतः यानात् तृतीया विभक्तिः। शिष्टाः यानस्य अधिकरणत्वम् उक्तवन्तः न दृश्यन्ते कुत्रापि अस्मिन् अर्थे। वयं शिष्टानां प्रयोगं प्रमाणत्वेन स्वीकुर्मः। शिष्टाः सर्वत्रापि गमनसाधनं यदस्ति तस्य तृतीया विभक्तिमेव प्रयुक्तवन्तः सन्ति। रथेन गच्छति, वाहनेन गच्छति, नौकया गच्छति, तृतीयान्तस्य प्रयोगमेव कृतवन्तः सन्ति। सप्तम्याः प्रयोगः कुत्रापि न दृश्यते शिष्टानां प्रयोगे। तस्मात् कारणात् वयं तृतीयामेव वदामः। स च प्रयोगः एव साधुः इति ग्रन्थकारः। अग्रिमं वाक्यं मह्यं महती शिरोवेदना। अद्य पाठने तावान् उत्साहः नास्ति। कारणं किं जानन्ति? अद्य मह्यं महती शिरोवेदना। मम महती शिरोवेदना इति प्रयोक्तव्यं। मह्यं शिरोवेदना, मह्यं ज्वरः, मह्यम् उदरवेदना अस्ति, एवं वाक्यं न प्रयोक्तव्यं। मम शिरोवेदना। शिरोवेदना मत्सम्बन्धिनी अस्ति, अतः सम्बन्धसामान्ये षष्ठी विभक्तिः भवति। अत्र सम्प्रदानस्य निमित्तस्य वा न कोऽपि अवसरः येन चतुर्थी प्रयुज्येत। यदि सम्प्रदानं स्यात् अथवा यदि निमित्तं स्यात् तर्हि चतुर्थी विभक्तेः प्रयोगः युज्यते। तस्य अवसरः नास्ति अत्र। अतः मम शिरोवेदना इत्येव प्रयोक्तव्यम्। मम इति षष्ठ्यन्तं पदं सम्बन्धं द्योतयति। शिरोवेदनायाः मम च सम्बन्धः अस्ति, सम्बन्धं द्योतयति। एवमेव मम दुःखं, मम सुखं, मम सन्तोषः इत्यादयः प्रयोगाः। किमपि मधुरं वचनं श्रुतं, मह्यं महान् आनन्दः जातः इति केचन वदन्ति। किं वक्तव्यं? मम महान् आनन्दः जातः। एवमेव तेन कारणेन मह्यम् अतीव दुःखं जातम् इति न वक्तव्यं। मम अतीव दुःखं जातम्। मम दुःखं, मम सुखं, मम सन्तोषः इत्यादयः प्रयोगाः करणीयाः। शिरोवेदना मां बाधते इति भङ्ग्यन्तरेण अपि एतस्य वाक्यस्य आशयः प्रकटयितुं शक्यः। मह्यं महती शिरोवेदना इति पूर्वं यदुक्तमासीत् तत्र यः आशयः अस्ति तम् आशयम् अन्यया भङ्ग्या भङ्ग्यन्तरेणापि प्रकाशयितुं शक्यं। कथम् इति चेत् शिरोवेदना मां बाधते, शिरोवेदना मां पीडयति, एवं भङ्ग्यन्तरेणापि एतस्य वाक्यस्य आशयः प्रकटयितुं शक्यः। कथमपि
मह्यं शिरोवेदना इति तो न वक्तव्यमेव। प्रसंगवशात् स्मृतम् इति कारणतः अन्यदपि वाक्यं वदामि। तदग्रे अत्र पुस्तके अस्ति वा न जानामि। रामायणस्य कथा कथ्यते बालमुद्दिश्य। दशरथः अयोध्यायाः राजा अस्ति। दशरथाय चत्वारः पुत्राः। मातृभाषा प्रभावकारणतः दशरथाय चत्वारः पुत्राः इति कदाचित् वाक्यप्रयोगः क्रियते। तत्रापि चतुर्थी कथमपि न संभवति। दशरथस्य चत्वारः पुत्राः। किं भवति? वयं मातृभाषा प्रभावकारणतः एकैकं शब्दं स्वीकृत्य तस्य अनुवादं कुर्वन्तः गच्छेम। दशरथ को वा अथवा अन्यत् किमपि हिंदी भाषायां कन्नड भाषायां यदस्ति तस्य केवलम् अनुवादं दशरथाय इति कुर्मः। अनन्तरं चत्वारः पुत्राः। अतः तथा न वक्तव्यं। दशरथस्य चत्वारः पुत्राः इत्येव वक्तव्यं। मम शिरोवेदना तथा वक्तव्यम्। अन्तिमं वाक्यम्। एतत् चलचित्रं मह्यं नितरां प्रियम्। चलचित्रम् अथवा चलच्चित्रम् अथवा चलत् चित्रं त्रयमपि शुद्धम् इति पूर्वं चिन्तितमस्ति। एतद् चलचित्रं मह्यं नितरां प्रियम्। मह्यं प्रियम् इति प्रयोगः न युक्तः। मम प्रियम् इति प्रयोक्तव्यम्। मह्यं प्रियं न मम प्रियम्। प्रिय शब्दः कप् प्रत्ययान्तः। प्रिय शब्दः क प्रत्ययान्तः। इगुपद ज्ञाप्रीकिरः कः इति सूत्रमस्ति। तेन सूत्रेण कप् प्रत्ययः भवति कर्त्रर्थे। कप् प्रत्ययः कृत्। अतः प्रियः इति कृदन्तमस्ति। कप् प्रत्ययः कृत् अस्ति। अतः कर्तृकर्मणोः कृति इति सूत्रेण षष्ठी स्यात्। अतः मम प्रियः चलच्चित्रं मम नितरां प्रियम्। चतुर्थ्याः तु न अवसरः अत्र। कदाचित् चतुर्थी एव वक्तव्या इति अनुरोधः क्रियते चेत् एवं न वक्तव्यम्। एतत् चलचित्रं मह्यं नितरां रोचते। रोचते इत्यस्य प्रयोगः क्रियते चेत् चतुर्थी विभक्तिः वक्तव्या एव। अतः एतत् चलचित्रं मह्यं नितरां रोचते अथवा एतत् चलचित्रं मम नितरां प्रियम् इति वा प्रयोगः करणीयः। अग्रिमम् एकं वाक्यम् उक्त्वा उपसंहारं करोमि। पृष्ठसंख्या 119। मम मरणस्य भीतिः सर्वथा नास्ति। मरणात् भीतिः इति प्रयोगः उचितः। मरणस्य भीतिः न मरणात् भीतिः इति प्रयोगः उचितः। भीत्रार्थानां भयहेतुः इति सूत्रेण भयहेतोः अपादानं विहितम्। मरणम् इति यदस्ति तदत्र अपादानं भवति। अपादानं विहितं। मरणम् एव अत्र भयहेतुः। तस्मात् मरणशब्दात् पंचमी स्यात्। अतः मरणात् भीतिः। मम मरणात् भीतिः नास्ति। अतः मरणात् भीतिः इति प्रयोगः। मरणसंबन्धिनी भीतिः इति व्याख्याय समाधानं तु अगतिकगत्या। कश्चन वदति मम मरणस्य भीतिः नास्ति इत्येव वदति। भीत्रार्थानां भयहेतुः तस्मात् कारणात् मरणस्य भयहेतुत्वात्
पञ्चमी विभक्तिः भवेत् इति वदामि चेत् न मरणसम्बन्धिनी भीतिः, सम्बन्धं केवलं वक्तुम् इच्छामि, तस्मात् कारणात् मरणस्य भीतिः इत्येव वदामि। शुद्धम् इति वदति चेत् अगतिकगत्या अन्या गतिः नास्ति इति कारणतः एवमपि प्रयोक्तुं शक्यम् इति वदेम। किन्तु उचितः प्रयोगस्तु मरणात् भीतिः इत्येव करणीयः। एतावदुक्त्वा अद्यतनं पाठं समापयामि। नमो नमः।